अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ तावत् प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी सिंगापुरदेशे अद्य स्वीयं समकक्षं लॉरेन्स वोंग इत्येतं सम्मिलेत्। सिंगापुर भारत रणनीतिकसहभागितायाः प्रगतेः कुर्यात् च समीक्षाम्। पारस्परिकहितस्य क्षेत्रीय वैश्विक प्रकरणेषु अपि भवेत् विचारः। गतदिने ब्रुनेई दारुस्सलाम देशस्य सफलयात्रां सम्पाद्य सिंगापुरं प्राप्तस्य प्रधानमन्त्रिणः मोदिना समाचरितं भव्यं स्वागतम्। अद्य राष्ट्रिय शिक्षक दिवसः अस्ति आचर्यमाणः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः देशस्य 82 शिक्षकेभ्यः प्रदद्यात् सम्माननम्। नवदिल्ली स्थिते विज्ञानभवने भवेत् समारोहस्य समायोजनं। पुरस्कारत्वेन प्रत्येक शिक्षकार्थं 50,000 रूप्यकाणि, एकं सम्मानपत्रकम् अथ रजतपदकमेकं प्रदास्यते। जम्मू कश्मीरे विधानसभायाः तृतीय चरणार्थम् अथ हरियाणा विधानसभा निर्वाचनार्थं निर्वाचनायोगः अद्य अधिसूचनां प्रकाशयेत्। जम्मू कश्मीरे द्वितीय चरणस्य 26 विधानसभासनेषु नामाङ्कनप्रपूर्तेः अद्य अन्तिमतिथिः। सेनात्रयस्य प्रथमे संयुक्तसैन्याधिपति सम्मेलने अद्य रक्षामन्त्री राजनाथ सिंहः भवेत्। सम्मिलितः सम्मेलनस्य विषयः अस्ति शक्तिसम्भृतं सुरक्षितं च भारतम् इति। गतदिनात् समारब्धे सम्मेलने एकस्मिन्नेव स्थाने सर्वैः सैन्याधिपतिभिः समं समाचर्यमाणा सुरक्षा प्रकरणेषु चर्चा। अद्य प्रभृति समारब्धः स्यात् अन्ताराष्ट्रिय सौर महोत्सवः। भारते प्रथमं तावत् आयोज्यमानस्य एतस्य महोत्सवस्य उद्देश्यं सौराधारितोर्जायाः उपयोगाय अस्ति। प्रभावशाली वैश्विक सहभागितापरकीयम् अनुकूलपरिस्थितिनिर्माणम्। अथ पेरिस् पैरालम्पिक् प्रतियोगितायाः सप्तमे दिने भारतेन स्वर्णपदकद्वयं समेत्य पदकचतुष्टयम् अवाप्तम्। धनुर्वेदक्रीडकः हरविन्दर सिंहः स्वर्णपदकं प्राप्तवान्। तत्रैव क्लब थ्रो इत्येतस्यां स्पर्धायां धर्मवीरः स्वर्णपदकम् अथ प्रणवसूरमा इत्येषः रजतपदकं प्राप्तवन्तौ। साम्प्रतं यावत् भारतस्य पार्श्वे 5 स्वर्णपदकानि 24 पदकानि च आहत्य सन्ति। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः सिंगापुरदेशस्य प्रधानमन्त्रिणा लॉरेन्स वोंग इत्येतेन समं वार्तां समाचरेत्। अत्रान्तरे नेतृद्वयमपि भारत-सिंगापुरयोः रणनीतिकसहभागितायाः समीक्षां कुर्यात् अथ पारस्परिकहितगतेषु क्षेत्रीय वैश्विक प्रकरणेषु विचारादानप्रदानमपि कुर्यात्। ब्रुनेई दारुसलाम देशस्य स्वीयां सफलां यात्रां सम्पाद्य प्रधानमन्त्री मोदी गतदिने सिंगापुरं प्राप्तवान्। सिंगापुरस्य प्रधानमन्त्री तदीयसम्माने गतसायं रात्रिभोजायोजनं समाचरितवान्। एकस्मिन् सामाजिके सञ्जालपटले प्रधानमन्त्री मोदी उल्लिखितवान् यत् वोंग इत्येतेन समम् अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु चर्चा समाचरिता। असौ एतदपि उक्तवान् यत् भारतं सिंगापुरेण समं निजमित्रतासम्बन्धस्य महत्त्वं सदैव ख्यापयति। ध्येयास्पदम् एतदपि यत् प्रधानमन्त्री मोदी सिंगापुरस्य राष्ट्रपतिं समेत्य अनेकैः अन्यगणमान्यैः सममपि अद्यैव मन्त्रणां कुर्यात्। ब्रुनेई दारुस्सलाम देशस्य सफलप्रवासात् पश्चात् 2 दिवसीय प्रवासमभिलक्ष्य सिंगापुरदेशं प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः पारम्परिकं स्वागतं तत्रत्यैः प्रवासि भारतीयैः अनुष्ठितम्। एतस्मिन् अवसरविशेषे तत्र लघुभारतस्य दर्शनमिव सञ्जातम्। तत्र महाराष्ट्रस्य पारम्परिकमृदङ्गवादनपुरस्सरं प्रधानमन्त्रिणः स्वागतं जातं। प्रधानमन्त्री अपि स्वयं मृदङ्गवादनतत्परः दृष्टः। इतः पूर्वं ब्रुनेई दारुस्सलाम देशस्य स्वीये प्रवासावधौ प्रधानमन्त्री मोदी तत्रत्यं सुल्तान पदासीनं हाजी हसनल वोल्किया इत्येतं सम्मिलितवान्। उभौ नेतारौ प्रतिनिधिमण्डलस्तरीयं संवादं साधितवन्तौ। प्रधानमन्त्री मोदी तावत् राजपरिवारेण प्राप्तं विशेषस्वागतम् उद्दिश्य स्वपक्षतः कृतज्ञतां प्रकटितवान्। भविष्ये द्वयोः देशयोः मध्यगतः सहयोगः सामरिकस्तरं प्रति अपि प्रापयितुं तेन सबलमाशा प्रकटिता। एतदतिरिच्य भारतस्य पूर्वं प्रति कार्यान्वयननीतेः अन्तर्गतं ब्रुनेई दारुस्सलाम देशस्य माहात्म्यं तेन निरूपितम्।
शिक्षकदिवसावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्लीस्थिते विज्ञानभवने आयोज्यमाने कार्यक्रमे चितेभ्यः 82 शिक्षकेभ्यः ऐषमः राष्ट्रियशिक्षकपुरस्कारं प्रदद्यात्। प्रवर्तमानवर्षे शिक्षकपुरस्कारलब्धकेषु 50 शिक्षकाः विद्यालयीयशिक्षया अथ साक्षरताविभागेन सम्बद्धाः सन्ति। एते शिक्षकाः 28 राज्येभ्यः केन्द्रशासितप्रदेशत्रयस्य अथ 6 सङ्घटनेभ्यः चिताः सन्ति। एतदतिरिच्य उच्चशिक्षाविभागस्य 16 अथ कौशलविकासोद्यमितामन्त्रालयस्य अपि 16 शिक्षकाः समानयिष्यन्ते। शिक्षकेभ्यः राष्ट्रियपुरस्कारप्रदानस्य उद्देश्यं वस्तुतः शिक्षाक्षेत्रे तेषां शिक्षकाणाम् अद्वितीययोगदानस्य सम्माननमात्रमस्ति। यैः शिक्षायाः गुणवत्तायामेव परिष्कारः न कृतः, प्रत्युत निजछात्राणां जीवनमपि परिष्कृतमस्ति। पुरस्कारत्वेन प्रत्येकशिक्षकार्थं 50,000 रूप्यकाणि, एकं सम्मानपत्रम् अथ रजतपदकमेकं प्रदास्यते। शिक्षकदिवसावसरे अद्य सर्वेभ्यः शिक्षकेभ्यः विशेषरूपेण अमृतोद्यानम् उद्घाटितं भवेत्। सामान्यजनेभ्यः तावत् प्रत्येकं सोमवासरं विहाय सेप्टेम्बर् मासस्य 15 दिनाङ्कं यावत् अमृतोद्यानमेतत् उद्घाटितं स्यात् इति अवधेयास्पदम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या महाराष्ट्रस्य 3 दिवसीयां यात्राम् अकरोत्। ह्यः राष्ट्रपतिः स्वीययात्रायाः तृतीये अन्तिमे च दिने महाराष्ट्रस्य लातूर् जनपदस्य उदगीर् इत्यत्र विश्वशान्तिबुद्धविहारस्य उद्घाटनम् अकरोत्। एतस्मिन् बुद्धविहारे एकस्मिन् पर्याये न्यूनातिन्यूनं 100 जनाः ध्यानं कर्तुं शक्नुवन्ति। अत्रान्तरे राष्ट्रपतिः उदयगिरि महाविद्यालयस्य प्राङ्गणे शासन आपल्यादारी अथ मुख्यमंत्री माझी लड़की बहिन योजना इत्येतयोः लाभार्थिनीः अमिलत्। अत्रावसरे राष्ट्रपतिः अवदत् यत् भारतप्रशासनेन लखपति दीदी इत्यस्य लक्ष्यं 2 कोटितः अभिवर्ध्य 3 कोटिमितं कृतमस्ति। महाराष्ट्रे महिलानां योगदानम् उदाहरन्ती द्रौपदी मुर्मुवर्या उक्तवती यत् अत्रत्य महिलानां योगदानं स्वर्णाक्षरैः अंकितमस्ति इति। प्रथमस्य 2 दिवसीयस्य JCC इत्याख्यस्य संयुक्तसैन्याधिपतिसम्मेलनस्य समायोजनं ह्यः प्रभृति जायमानमस्ति। रक्षामन्त्री राजनाथसिंहः शक्तिसंयुतं सुरक्षितं च भारतं सशस्त्रसैन्यबलानां रूपान्तरणम् इत्येतस्मिन् विषये आयोजिते सम्मेलने अद्य भागं गृह्णीयात् अथ शीर्षस्तरीयैः वरिष्ठाधिकारिभिः च सह रक्षापरं विमर्शं कुर्यात्। अत्र रक्षाप्रमुखः जनरल अनिल चौहान इत्यसौ समारोहस्य उद्घाटनं विहितवान्। सम्मेलने एतस्मिन् भविष्ये युद्धानि आलक्ष्य सज्जता, रक्षाक्षेत्रे आत्मनिर्भरतां प्राप्तुं प्रशासनस्य आत्मनिर्भरतापरः उपक्रमः च इत्येतेषु विषयेषु अधिकावधानं दीयमानमस्ति। तावत् रक्षाप्रमुखः जनरल अनिल चौहान इत्यसौ सेनात्रयस्य समेकितप्रयासान् विशिष्य श्लाघितवान्। हरियाणा विधानसभा निर्वाचनाय अद्य अधिसूचना प्रकाशिता स्यात्। एतेन सममेव नामाङ्कनपत्रप्रपूर्तेः प्रक्रिया अपि समारब्धा भवेत्, या हि खलु सेप्टेम्बर् मासस्य 12 दिनाङ्कं यावत् प्रवर्तयिष्यते। निर्वाचनयोगद्वारा नवत्वेन प्रकाशितस्य निर्वाचनकार्यक्रमस्य अन्तर्गतं राज्ये अक्टोबर् मासस्य 1 दिनाङ्के मतदानम् आयोजयिष्यते। एतदनु अक्टोबर् मासस्य 8 दिनाङ्के मतगणनायाः अनन्तरं परिणामघोषणा भविष्यति। जम्मूकश्मीरक्षेत्रे विधानसभा निर्वाचनस्य प्रथमचरणार्थं प्रचाराभियानं तीव्रीभूतमस्ति। एतस्मिन् हि प्रथमे चरणे मतदानं सेप्टेम्बर् मासस्य 28 दिनाङ्के भविष्यति। 77,300 अपसारणस्य अनन्तरम् आयोक्ष्यमाणे प्रथमनिर्वाचने विभिन्नदलानि विजयावाप्तये यतमानानि दृश्यन्ते। भाजपा इत्येतेन दलेन स्वप्रत्याशिनां घोषणां विधाय स्वीयरणनीत्यनुसारं कार्यं समारब्धमस्ति। तत्रैव कांग्रेसदलीयाः नेतारः अपि रामबनानन्तनागजनपदयोः प्रचाराभियानम् आरब्धवन्तः। अवधातव्यं यत् विधानसभानिर्वाचनस्य तृतीयचरणाय अधिसूचना अद्य प्रकाशिता भवेत्। सहैव नामाङ्कनप्रक्रिया अपि अद्यारभ्य सेप्टेम्बर् मासस्य 12 दिनाङ्कं यावत् प्रवर्तेत। स्लोवेनिया देशस्य राजधान्यां स्थितस्य ल्यूब्ल्याना विश्वविद्यालयस्य भाषाविज्ञानविभागेन वैदिकं लौकिकं च संस्कृतम् इत्येतस्मिन् विषये 2 सप्ताहात्मिक्याः कार्यशालायाः
सफलम् आयोजनम् अनुष्ठितम्। एतस्यां कार्यशालायां जर्मनी, इटली, पोलैंड, हंगरी, स्लोवेनिया, क्रोएशिया, रोमानिया, बल्गेरिया, सर्बिया इत्येतेभ्यः देशेभ्यः चिताः 20 संख्याकाः छात्राः सहभागं कृतवन्तः। कार्यशालायाम् एतस्यां प्रतिदिनम् 8 होरावधिकम् अध्यापनं स्लोवेनिया देशस्य प्रोफेसर लुका रेपान्सिक् इत्येषः, क्रोएशिया देशस्य प्रोफेसर इवान एंड्रियानिच इत्येषः अथ च भारतस्य प्रोफेसर चंद्रभूषण झाः कृतवन्तः। तत्र अपठितानां वैदिकमन्त्राणाम् आङ्ग्लानुवादः, संस्कृतव्याकरणस्य आरम्भिकः उच्चस्तरीयः च प्रयोगः, संस्कृतसम्भाषणम् इत्येतेषु विषयेषु विशेषावधानं प्रदत्तं गतम्। प्रोफेसर लुका इत्येतेन वैदिकसूक्तानां पारायणव्याख्यानपरं सत्रं रमणीये सुविस्तृते उद्याने अनुष्ठितं, यद् वीक्ष्य हि पुरातनस्य गुरुकुलीय सांस्कृतिकपरिवेशस्य स्मरणमकस्मात् जायेत नाम। कार्यशालायां सहभागं कृत्वा सर्वे प्रतिभागिनः, आचार्याः च उत्साहिताः, प्रसन्नाः च दृष्टिं गताः। सर्वेभ्यः जनेभ्यः नमस्कारः। मम नाम स्टेफन। ऐषमः पेरिस् पैरालम्पिक् प्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनं निरन्तरं जायमानमस्ति। भारतार्थं बुधवासरः विशेषः दिवसः सिद्धः, यत्र भारतेन स्वर्णपदकद्वयं जितं। हरविन्दर सिंह, धर्मवीर इत्येताभ्यां स्वर्णपदकं जितं। प्रणव सूरमा इत्येतेन तावत् रजतपदकं विजितम्। अथ अजित सिंह पुरुषवर्गे कुन्तकक्षेपणस्य स्पर्धायां भारताय रजतपदकं प्रापितवान्। रजतपदकेन सह एव वस्तुतः एतस्याः स्पर्धायाः कांस्यपदकमपि सुन्दर सिंह गुर्जर इत्येतेन भारतीयदलाय प्रापितम्। पेरिस् पैरालम्पिक् प्रतियोगितायाः उच्चकूर्दनस्पर्धायामपि भारतीयाः क्रीडकाः रजतपदकं, कांस्यपदकं च प्राप्तवन्तः। शरत्कुमारः अत्र रजतपदकम्, अथ मरियप्पन् इत्यसौ कांस्यपदकं जेतुं सफलौ जातौ। पेरिस् पैरालम्पिक् प्रतियोगितायां धनुर्वेदक्रीडकस्य हरविन्दर सिंहस्य स्वर्णपदकार्जयम् अवलम्ब्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुः तं वर्धापितवती। राष्ट्रपतिना सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितं यत् ऐषमः पेरिस् पैरालम्पिक् प्रतियोगितायां पुरुषाणां व्यक्तिगतायां धनुर्वेदस्पर्धायां स्वर्णपदकं प्राप्तवते हरविन्दर सिंहाय मदीयाः हार्दिक्यः शुभकामनाः। पैरालम्पिक् प्रतियोगितायां हरविन्दर इत्येतस्य अनुक्रमं द्वितीयं पदकमिदमस्ति, अथ भारताय धनुर्वेदस्पर्धायाम् एतत् हि प्रथमं स्वर्णपदकम् इति। तदीयम् असाधारणप्रदर्शनं नूनं प्रेरणाप्रदमस्ति। अहं कामये यदसौ त्रिवर्णध्वजम् इतः अपि अधिकं गौरवान्वितं कुर्यात् इति। एतद्धि वार्ता संस्करणमधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।